अथ श्रीनारायणकवचम्। राजोवाच यया गुप्तः सहस्राक्षः सवाहार्नृपुसैनिकान् क्रीडन्नीव विनिर्जित्य त्रिलोक्या विभुजे श्रियम् भगवंस्तन्ममाख्याहि वर्मनारायणात्मकम् यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितस्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्माः तदैहैकमनः शृणु। विश्वरूप उवाच धौतानघ्रीपाणिराचं सपवित्र उदन्मुखः कृत्स्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म सन्नहायेद्भयागते पादयोर्जानुनोरुर्वो रुदरे हृद्धथोरसि मुखे शिरस्यानुपूर्व्यादोंकारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादीयकारान्तम् अङ्गुल्यङ्गुष्ठपर्वसु न्यसेदधृदय ओंकारं विकारम् अनुमूर्धनि सकारं तु भ्रुवो मध्ये नकारं शिखया दिशेत् वेकारं नेत्रयो युञ्ज्यान् नकारं सर्वसन्धिषु मकारमन्त्रमुद्दिश्य मन्त्रमूर्ति भवेद्बुधः सविसर्गं फडन्तं तत् सर्वदिक्षु विनिर्दिशेत् आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्ति मिमं मन्त्रमुदाहरेत्। ॐ हरिविद्याध्यानमं सर्वरक्षां नस्तानघ्रिपद्मः पतगेन्द्रपृष्ठे दरारिचर्मासिगदेषु चाप पाषाणदधानोष्टगुणोष्टबाहु जलेषु मां रक्षतु मतस्य मूर्ति यादो गणेभ्यो वरुणस्य पाशात् अस्थलेषु मायावटुवामनो व्यात त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजीमुखादिषु प्रभुः पायान्नरसिंहो सूरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्नपतश्च गर्भः रक्षत्वसौमाध्वनियज्ञकल्पः स्वद्रष्टयोनीतधरो वराह रामोद्रिकूटे स्वथ विप्रवासे सलक्ष्मणो व्याधभरताग्रजोऽस्मान् मामुर्गधर्मादखिलात् प्रमादा नारायणः पातु नरश्च हासात् दत्तसत्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारोऽवतु कामदेवाद् धयशीर्षा मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात्कुर्मो हरिमां निरयादशेषात् धन्वन्तरि भर्गवान् पात्वपथ्याद्वन्द्वाद्भयाद्रिषभो निर्जितात्मा यज्ञश्च लोकादवताञ्जनान्ताद्बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधाद्
बुधस्तु पाखण्डगणप्रमादात् कल्किः कलहकालमलात् प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरव्याद् गोविन्दासन् गवमातवेनुः नारायणः प्राहन उदात्तशक्ति मध्यन्दिने विष्णुरिन्द्रपाणिः देवोपराहणे मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषो हृषिकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशो सिद्धरो जनार्दनः दामोदरो व्यादनुसन्धयं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तान्नलतीग्मनेमि भ्रमसमान्ताद् भगवत्प्रयुक्तं दन्दग्धिदन्दग्धरिसैन्यमाशु कक्षं यथावात् सखो हुतासः गदेशनिस्पर्शन विस्फुलिङ्गे निस्पिण्ड्य जितप्रियासि कुष्माण्डवैनायकयक्षरक्षो भूतग्रहांसचूर्णयारीन् त्वं यातु धानप्रमथप्रेतमात्री पिशाच विप्रग्रहघोरदृष्टीन् दरेन्द्रविद्रवै कृष्णपूरितो भीमस्वनोरे हृदयानि कम्पयन् त्वं तिग्मधारा शिवरारिसैन्य मिषप्रयुक्तो मम छिन्धि चक्षुषि चर्मच्छतचन्द्रछादय द्विषां घोनां हरपापचक्षुषां यन्नो भयं ग्रहेभ्यो भूतकेतुभ्यो निर्भय एव च सरीसृपेभ्यो दंदृष्टेभ्यो भूतेभ्यो होभ्यवा सर्वान्नितानि भगवन्नामरूपास्त्रकीर्तनात् प्रायान्तु सक्षयं सद्वयेन्नः श्रेयः प्रतीपकः गरुडो भगवान् स्तोत्रस्तोभच्छन्दोमयः प्रभु रक्षत्वशेषकृच्छेभ्यो विचक्षेन्नः स्वनामभिः सर्वापदभ्यो हरिनामरूपयानायुधानिनः बुद्धीन्द्रिय मनः प्राणान् पान्तु पार्षदभूषणः यथा हि भगवानेन वस्तुतः सदसच्चयत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवः यथैकात्मयानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वः स्वरूपेणः सदा सर्वत्र सर्वगः विदिक्षु धर्ममधः समन्तादन्तवर्हि भगवान् नारसिंहः प्रहापयं लोकभयं स्वनेन स्वतेजसां ग्रस्तसमस्ततेजः मघवन्निदमाख्यातं वर्मनारायणात्मकं विजयस्य अञ्जसा येन दंशितो सूरयूथपान् एतद्धारयमानस्तु यं यं पश्यन्ति चक्षुषा पदावासंसप्रीसे सद्धः साध्वसा तस्य विमुच्यते न कुस्रचिद्भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कहिर्चित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहोस मरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा
ययोचित्ररथस्त्रीभिर्वृतो यत्र द्विजक्षयः गगनान्यपतत्सधः सविमानो हैवाक्षिरः सवालखिल्यवचनादस्थिन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्छत्तक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधेसुरान् राजोवाच यया गुप्तः सहस्राक्षः सवाहार्नृपुसैनिकान् क्रीडन्नीव विनिर्जित्य त्रिलोक्या विभुजे श्रियं भगवंस्तन्ममाख्याहि वर्मनारायणात्मकम् यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे श्रीशुक उवाच वृतः पुरोहितस्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्माः तदैहैकमनः शृणु विश्वरूप उवाच धौतान् घ्रीपानिराच्यं सपवित्र उदन्मुखः कृत्स्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म सन्नहायेद् भयागते पादयोर्जानुनोरुर्वो रुदरे हृद्धथोरसि मुखे शिरस्यानुपूर्व्यादोंकारादिनी विन्यसेत् ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्धया प्रणवादीयकारान्तम् अङ्गुल्यङ्गुष्ठपर्वसु न्यसेदधृदय ओंकारं विकारं अनुमूर्धनि सकारं तु भ्रुवो मध्ये नकारं शिखया दिशेत् वेकारं नेत्रयो युञ्ज्यान् नकारं सर्वसन्धिषु मकारमन्त्रमुद्दिश्य मन्त्रमूर्ति भवेद्बुधः सविसर्गं फडन्तं तत् सर्वदिक्षु विनिर्दिशेत् आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्ति मिमं मन्त्रमुदाहरेत् ॐ हरिविद्याध्यानमं सर्वरक्षां नस्तानघ्रिपद्मः पतगेन्द्रपृष्ठे दरारिचर्मासिगदेषु चाप पाषाणदधानोष्टगुणोष्टबाहु जलेषु मां रक्षतु मतस्य मूर्ति यादो गणेभ्यो वरुणस्य पाशात् अस्थलेषु मायावटुवामनो व्यात त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजीमुखादिषु प्रभुः पायान्नरसिंहो सूरयूथपारिः विमुञ्चतो यस्य महाटहासं दिशो विनेदुर्नपतश्च गर्भः रक्षत्वसौ माध्वनियज्ञकल्पः स्वद्रष्टयोन्नीतधरो वराह रामोद्रिकूटे स्वथ विप्रवासे सलक्ष्मणो व्याधभरताग्रजोऽस्मान् मामुर्गधर्मादखिलात् प्रमादा नारायणः पातु नरश्च हासात्
दत्तसत्त्वयोगादथ योगनाथः पायाद्गुणैः सह कपिलः कर्मबन्धात् सनत्कुमारोऽवतु कामदेवाद् धयशीर्षा मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात्कुर्मो हरिमां निरयादशेषात् धन्वन्तरि भर्गवान् पात्वपथ्याद्वन्द्वाद् भयाद्रिषभो निर्जितात्मा यज्ञश्च लोकादवताञ्जनान्ताद् बलोगनात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधाद् बुद्धस्तु पाखण्डगणप्रमादात् कल्किः कलेः कालमलात् प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरव्याद् गोविन्दासन् गवमातवेनुः नारायणः प्राहन उदात्तशक्ति मध्यन्दिने विष्णुरिन्द्रपाणिः देवोपराहणे मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषो हृषिकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशो सिधरो जनार्दनः दामोदरो व्यादनुसन्धयं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तान्नलतीग्मनेमि भ्रमसमान्ताद् भगवत्प्रयुक्तं दन्दग्धिदन्दग्धरिसैन्यमाशु कक्षं यथावात् सखो हुतासः गदेशनिस्पर्शन विस्फुलिङ्गे निस्पिण्ड्य जितप्रियासि कुष्माण्डवैनायकयक्षरक्षो भूतग्रहांसचूर्णे चूर्णयारीन् त्वं यातु धानप्रमथप्रेतमात्री पिशाच विप्रग्रहघोरदृष्टीन् दरेन्दविद्रवै कृष्णपूरितो भीमस्वनोरे हृदयानि कम्पयन् त्वं तिग्मधारा शिवरारिसैन्य मिषप्रयुक्तो मम छिन्धि छिन्धि चक्षुषि चर्मच्छतचन्द्रछादय द्विषां घोनां हरपापचक्षुषां यन्नो भयं ग्रहेभ्यो भूतकेतुभ्यो निर्भय एव च सरीसृपेभ्यो दंदृष्टेभ्यो भूतेभ्यो होभ्यवा सर्वान्नितानि भगवन्नामरूपास्त्रकीर्तनात् प्रायान्तु सक्षयं सद्वयेन्नः श्रेयः प्रतीपकः गरुडो भगवान् स्तोत्रस्तोभच्छन्दोमयः प्रभु रक्षत्वशेषकृच्छेभ्यो विचक्षेन्नः स्वनामभिः सर्वापदभ्यो हरिनामरूपयानायुधानिनः बुद्धीन्द्रिय मनः प्राणान् पान्तु पार्षदभूषणः यथा हि भगवानेन वस्तुतः सदसच्चयत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवः यथैकात्मयानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वः स्वरूपेणः सदा सर्वत्र सर्वगः विदिक्षु दिक्षु धर्ममधः समन्तादन्तवर्हि भगवान् नारसिंहः प्रहापयं लोकभयं स्वनेन स्वतेजसां ग्रस्तसमस्ततेजः मघवन्निदमाख्यातं वर्मनारायणात्मकं
विजेस्यस्यञ्जसा येन दंशितोऽसुरयूथपान् एतद्धारयमानस्तु यं यं पश्यन्ति चक्षुषा पदावासंसप्रीसे सद्धः साध्वसा तस्य विमुच्यते न कुस्रचिद्भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कहिर्चित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहोस मरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययो चित्ररथस्त्रीभिर्वृतो यत्र द्विजक्षयः गगनान्यपतत्सधः सविमानो हैवाक्षिरः स वालखिल्यवचनादस्थिन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्छत्त क्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधेसुरान् राजोवाच यया गुप्तः सहस्राक्षः सवाहार्नृपुसैनिकान् क्रीडन्नीव विनिर्जित्य त्रिलोक्या विभुजे श्रियम् भगवंस्तन्ममाख्याहि वर्मनारायणात्मकम् यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे श्रीशुक उवाच वृतः पुरोहितस्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्माः तदैहैकमनः शृणु विश्वरूप उवाच धौतान् घ्रीपानिराच्यं सपवित्र उदन्मुखः कृत्स्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म सन्नहायेद् भयागते पादयोर्जानुनोरुर्वो रुदरे हृद्धथोरसि मुखे शिरस्यानुपूर्व्यादोंकारादीनि विन्यसेत् ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्धया प्रणवादीयकारान्तम् अङ्गुल्यङ्गुष्ठपर्वसु न्यसेदधृदय ओङ्कारं विकारम् अनुमूर्धनि सकारं तु भ्रुवो मध्ये नकारं शिखया दिशेत् वेकारं नेत्रयो युञ्ज्यान् नकारं सर्वसन्धिषु मकारमन्त्रमुद्दिश्य मन्त्रमूर्ति भवेद्बुधः सविसर्गं फडन्तं तत् सर्वदिक्षु विनिर्दिशेत् आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्ति मिमं मन्त्रमुदाहरेत् ॐ हरिविद्याध्यानमं सर्वरक्षां नस्तानघ्रिपद्मः पतगेन्द्रपृष्ठे दरारिचर्मासिगदेषु चाप पाषाणदधानोष्टगुणोष्टबाहु जलेषु मां रक्षतु मतस्य मूर्ति यादो गणेभ्यो वरुणस्य पाशात् अस्थलेषु मायावटुवामनो व्यात त्रिविक्रमः खेवतु विश्वरूपः
दुर्गेष्वटव्याजीमुखादिषु प्रभुः पायान्नरसिंहो सूरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्नपतश्च गर्भः रक्षत्वसौमाध्वनियज्ञकल्पः स्वद्रष्टयोनीतधरो वराह रामोद्रिकूटेष्वथ विप्रवासे सलक्ष्मणो व्याधभरताग्रजोऽस्मान् मामुर्गधर्मादखिलात् प्रमादा नारायणः पातु नरश्च हासात् दत्तसत्त्वयोगादथ योगनाथः पायाद्गुणैः सह कपिलः कर्मबन्धात् सनत्कुमारोऽवतु कामदेवाद् धयशीर्षा मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात्कुर्मो हरिमां निरयादशेषात् धन्वन्तरि भर्गवान् पात्वपथ्याद्वन्द्वाद्भयाद्रिषभो निर्जितात्मा यज्ञश्च लोकादवताञ्जनान्ताद्बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधाद् बुद्धस्तु पाखण्डगणप्रमादात् कल्किः कलिः कालमलात् प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरव्याद् गोविन्दासन् गवमातवेनुः नारायणः प्राहन उदात्तशक्ति मध्यन्दिने विष्णुरिन्द्रपाणिः देवोपराहणे मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषो हृषिकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशो सिधरो जनार्दनः दामोदरो व्यादनुसन्धयं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तान्नलतीग्मनेमि भ्रमसमान्ताद् भगवत्प्रयुक्तं दन्दग्धिदन्दग्धरिसैन्यमाशु कक्षं यथावात् सखो हुतासः गदेशनिस्पर्शन विस्फुलिङ्गे निस्पिण्ड्य जितप्रियासि कुष्माण्डवैनायकयक्षरक्षो भूतग्रहांसचूर्णैश्चूर्णयारीन् त्वं यातु धानप्रमथप्रेतमात्री पिशाचविप्रग्रहघोरदृष्टीन् दरेन्दविद्रवै कृष्णपूरितो भीमस्वनोरे हृदयानि कम्पयन् त्वं तिग्मधारा शिवरारिसैन्य मिषप्रयुक्तो मम छिन्धि छिन्धि चक्षुषि चर्मच्छतचन्द्रछादै द्विषां घोनां हरपापचक्षुषां यन्नो भयं ग्रहेभ्यो भूतकेतुभ्यो निर्भय एव च सरीसृपेभ्यो दंदृष्टेभ्यो भूतेभ्यो होभ्यवा सर्वान्नितानि भगवन्नामरूपास्त्रकीर्तनात् प्रायान्तु सक्षयं सद्वयेन्नः श्रेयः प्रतीपकः गरुडो भगवान् स्तोत्रस्तोभच्छन्दोमयः प्रभु रक्षत्वशेषकृच्छेभ्यो विचक्षेन्नः स्वनामभिः सर्वापदभ्यो हरिनामरूपयानायुधानिनः बुद्धीन्द्रिया मनः प्राणान् पान्तु पार्षदभूषणः यथा हि भगवानेन वस्तुतः सदसच्चयत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवः।
यथैकात्मयानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपेणः सदा सर्वत्र सर्वगः विदिक्षु दिक्षु धर्ममधः समन्तादन्तवर्हि भगवान् नारसिंहः प्रहापयं लोकभयं स्वनेन स्वतेजसां ग्रस्तसमस्ततेजः मघवन्निदमाख्यातं वर्मनारायणात्मकं विजेस्यस्यञ्जसा येन दंशितोऽसुरयूथपान् एतद्धारयमानस्तु यं यं पश्यन्ति चक्षुषा पदावासंसप्रीसे सद्धः साध्वसा तस्य विमुच्यते न कुस्रचिद्भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कहिर्चित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहोसमरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययो चित्ररथस्त्रीभिर्वृतो यत्र द्विजक्षयः गगनान्यपतत्सधः सविमानो हैवाक्षिरः स वालखिल्यवचनादस्थिन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्छत्तक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधेसुरान्